श्री कौंडभट्ट विरचित भूषणसार ग्रंथे अद्य पाठस्य मुख्यांशाः कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रबोधितकर्मवद्भावस्य कुत्र प्रवृत्तिः कुत्र अप्रवृत्तिः इत्येवं विचारः। प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थप्रधानमिति मीमांसकोक्तरीत्या तन्न्यायस्य स्वरूपम् एवं तदागमे हि तदृश्यते इति न्यायस्यापि स्वरूपम् फलव्यापारयोरुक्तरीत्या व्यापारस्य सर्वदा धातर्थत्वम् प्रकृतिप्रत्ययार्थयो इति न्यायस्य कुत्र अप्रवृत्तिः तत्र किं वा प्रमाणम् इत्येवम् अंशाः अत्र वर्तन्ते। आदौ कर्मवद्भावस्य कुत्र प्रवृत्तिः कुत्र अप्रवृत्तिः। कर्मवत्कर्मणा तुल्यक्रियः इति कर्मवद्भावविधायकं सूत्रम्। भगवतपाणिनेराचार्यस्य अनुशासनमनुसृत्य कर्मस्थया क्रियया तुल्यक्रियः यः कर्ता सः कर्मवद् भवति इति कर्मवद्भावविधानस्य अर्थः। वस्तुतः तस्य कर्तृत्वमेव कर्मत्वं नास्ति, परंतु कर्ता कर्म भवति। नहि यदा कदापि कर्ता कर्म भवति, कर्म कर्ता न भवति। अतः अतिदेशस्वभावात् कर्ता कर्मवत् भवति इति कर्मवत्कर्मणा तुल्यक्रियः इत्यत्र वतिप्रत्ययान्ततया कर्मवतु इत्युक्तं भगवता पाणिनिना। यथा क्रियते घटश्चैत्रेण इत्यत्र क्रुञ् धातोः उत्पत्तिरूपफलवाचकत्वस्य शास्त्रेण अनुशिष्टत्वात् एतादृश कर्मवद्भावः सिद्ध्यति। परन्तु ज्ञायते घटस्वयमेव, ग्रामो गम्यते स्वयमेव इत्यादि सविषयकधातुषु अस्य कर्मवद्भावस्य प्रवृत्तिरस्ति वा न वा। यतोहि फलव्यापार उभयवाचकत्वेन सकर्मकत्वात् तत्र कर्मवद्भावस्य प्रवृत्तिरस्ति इति शंका। कर्मवद्भावस्य प्रवृत्तिरस्ति वा न वा इति संदेहः। यथा क्रियते घटश्चैत्रेण इत्यादौ कर्मवद्भावस्य प्रवृत्तिः, तथा ग्रामो गम्यते स्वयमेव ज्ञायते घटस्वयमेव इति सविषयधातुविषयेपि कर्मवद्भावस्य प्रवृत्तिः वर्तते वा न वा। तर्हि अत्र फलं किमपि नास्ति खलु इति चेत् अत्रापि फलं वर्तते। ज्ञानात्यादेः आवरणभङ्गरूपमेव फलं। घटादिप्रत्यक्षस्थले अंतःकरणं चक्षुरादिद्वारा घटादिविषयदेशं गत्वा तदा विषयाकारेण परिणमति। तदेव खलु चाक्षुषप्रत्यक्षं ज्ञायते। तत्र विषयाकारेण परिणाम एव अंतःकरणस्य वृत्तिरिति कथ्यते। तथा च वृत्त्या आवरणभङ्गः जायते। आध्यासिक तादात्म्य संबंधेन
విషయఘటాద్యవచ్ఛిన్నం యచ్చైతన్యం తస్య ఆవరకం యత్ అజ్ఞానం తన్నిష్టా యా ఆవరణశక్తి సైవ ఆవరణం ఇది కథ్యతే. తస్య ఆవరణస్య నిరుక్త జ్ఞానపద వ్యవహర్తవ్యావృత్యా భంగః జాయతే. భంగః నామ నాశः జాయతే. స ఏవ ఆవరణభంగస్య ఫలం నామ అజ్ఞానభంగస్య ఫలం. జ్ఞానంచ వ్యాపారः. ఏవంచ జ్ఞాకుర్యాదీనాం ఫలవ్యాపార ఉభయవాచ్యత్వేన సకర్మకత్వం అస్తి అత్రాపి కర్మభవద్భావస్య ప్రవృత్తిరస్తి వా న వా ఇది శంకాయాం శబ్దశాస్త్రే శాస్త్రకారాः ఏవం వ్యవస్థాం సహేతుకం ఉపదిశంతి స్మ. ఏషా వ్యవస్థ ఏవం వర్తతే. కర్తృప్సితమం కర్మ ఇది కర్మసంజ్ఞావిధాయకం సూత్రం. తాదృశ సూత్రవిహితం కర్మ త్రివిధం: నిర్వర్త్యం, వికార్యం, ప్రాప్యం చేతి. నిర్వర్త్యం నామ నిపూర్వక వృతుధాతోః చౌరాదికణ్యంతాత్తు అచోయతు ఇది సూత్రేణ యత్ప్రత్యయే నిర్వర్త్యం ఇది భవతి. నిర్వర్తనం ఇది యావత్. నిర్వర్తనం చ నిష్పాదనం. స్థితస్య వస్తునః అవస్థాంతర ప్రాప్తిరిత్యర్థః. యథా చైత్రः ఘటం కరోతి, కాష్టం భస్మ కరోతి. అతడు చైత్రः ఉత్పాదనకారణభూతేన మృదా ఘటం నిష్పాదయతి. అతः ఘటరూపేణ మృదः అవస్థాంతర ప్రాప్తి. తదేవ నిర్వర్తనం నిష్పాదనం ఇత్యర్థः. एवं काष्ठं भस्म करोति. अत्र भस्म इति निर्वर्च्यकर्म. काष्ठस्य भस्मरूपेण अवस्थान्तर प्राप्तिः. काष्ठं तु विकार्यकर्म न तु निर्वर्च्यकर्म. कुतः? विकारार्हत्वात्. अतः काष्ठं भस्म करोति इत्यत्र भस्म इति निर्वर्च्यकर्म, काष्ठं तु विकार्यकर्म भवति. विकार्यकर्म नाम विपूर्वक कृञि धातोः अर्हे कृच्यतृचश्च इत्यर्हार्थे नियत्प्रत्ययः विकारार्हं. यथा सुवर्णं कुण्डलं करोति, अत्र सुवर्णं विकारार्हं. तस्मात् काष्ठं भस्म करोति, सुवर्णं कुण्डलं करोति इत्यादौ काष्ठसुवर्णयोः विकार्यकर्मत्वं, भस्मकुण्डलयोः निर्वर्च्यकर्मत्वं. प्राप्यं कर्म नाम प्रत्यक्षादनुमानाद्वा यत्र न क्रियाकृतविशेषस्य उपलब्धिः नाम अवगतिः तदेव प्राप्यं कर्म. यथा ज्ञायते घटस्वयमेव, ग्रामो गम्यते स्वयमेव, स्वयमेव दृश्यते घटः स्वयमेव इत्यादौ क्रियाकृतविशेषस्य अनवगमात् न तत्र कर्मवद्भावः. यतो हि कर्मवद्भावेऽपि प्राप्य कर्मणि न कर्मवद्भावस्य प्रवृत्तिः. प्राप्यकर्म नाम प्रत्यक्षाद् अनुमानाद्वा यत्र न क्रियाकृतविशेषस्य उपलब्धिः नाम अवगतिः तदेव प्राप्यं कर्म. यथा चैत्रः घटं जानाति इत्यस्य ज्ञायते घटस्वयमेव, एवं ग्रामो गम्यते स्वयमेव, दृश्यते घटस्वयमेव, एवं प्रीत्या कर्मवद्भावे तत्र क्रियाकृतविशेषस्य अनवगमात् न तत्र कर्मवद्भावः. वस्तुतः चैत्रः घटं पश्यति,
चैत्रः ग्रामं गच्छति, चैत्रः घटं जानाति इत्यादि वाक्येषु न कर्मवद्भावस्य प्रवृत्तिरस्ति खलु। यदा कर्मवद्भावस्य प्रवृत्तिः विवक्षिता तदा कर्मवद्भावस्य प्रवृत्तिरस्ति वा न वा इति खलु शङ्का। परन्तु यत्र क्रियाकृतविशेषस्य अवगतिः तत्रैव कर्मवद्भावः। येषु स्तरेषु नाम ज्ञायते घटस्वयमेव, ग्रामो गम्यते स्वयमेव वा, दृश्यते घटस्वयमेव इत्यादि प्रयोगेषु क्रियाकृतविशेषस्य अनवगतिः, अतो न तत्र कर्मवद्भावस्य प्रवृत्तिः। एवञ्च सकर्मकत्वेपि प्राप्ये कर्मणि न कर्मवद्भावस्य प्रवृत्तिः क्रियाकृतविशेषस्य अनवगमात्। अत्र च किं वा गमकम् इति चेत्, नाम प्रमाणम् इति चेत्, कर्मवद्भावविधायके कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रे कर्मणा इति तृतीयान्तं पदं। तत्र तृतीयान्तस्य पदस्य किं वा प्रयोजनम् इति चेत्, साधु असि छिनत्ति स्थाली पचति इत्यादौ करणाधिकरणयोः कर्मवद्भाववारणाय तृतीयान्तं पदं निविष्टं सूत्रकारेण। करणत्वाद्यवस्थायां वस्तुतः असिस्थाल्योः व्यापारः न धातूपात्तः। प्रकृतिसूत्रे धातोरेकाचो क्रिया, धातोरेकाचो हरादे क्रिया समुहारे यमु इति सूत्रात् तु धातोरित्यस्य अनुवृत्ति वर्तते। धातोर्वाच्यया क्रियया तुल्यक्रियः कर्ता कर्मवतु इति तेन सूत्रार्थः लभ्यते। तेन करणाधिकरणयोः कर्तुः कर्मवद्भावस्य अप्रसक्त्या कर्मणा इति सूत्रे वर्तते खलु, कर्मवत्कर्मणा इति। कर्मणा इत्येतत् सामर्थ्यात् तु दृश्यमानकर्मनिष्ठविशेष्यप्रयोजककर्मस्थक्रिया इत्यर्थः निरपेक्षतया लभ्यते। तादृशी क्रिया निर्वर्त्यविकारयोरेव न प्राप्ये। तस्मात् प्राप्ये कर्मणि कर्मवद्भावस्य अप्रवृत्य दृश्यते घटस्वयमेव, गम्यते ग्रामस्वयमेव इत्यादि प्रयोगाः अप्रामाणिकाः भवन्ति। तस्मात् निर्वर्त्ये विकार्ये च कर्मवद्भावप्रवृत्यर्थं कुर्यादेः सकर्मकत्वम् आवश्यकमेव। तेषामपि फलवाचकत्वम् अंगीकार्यम्। एवम् अस्त्यादितः स्थित्यादिफलस्य सर्व अनुभवसिद्धत्वात् अकर्मकाणां विषयेपि निर्विवादमेव। भूसत्तायाम् इत्येतदनुशासनाच्च। एवं सर्वेषां धातूनां फलव्यापार उभयवाचकत्व अंगीकारात् द्व्यर्थपचिः इति कारकेतुसूत्रव्याख्यानावसरे फणिभाष्ये भगवता पतञ्जलिमहर्षिणा स्पष्टमुक्तम्। प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायः मीमांसकैः आश्रियते। तत्र धातुसामान्यस्य फलव्यापार उभयवाच्यत्वम् अस्तु, परन्तु प्रधानोपसर्जने प्रत्ययप्रकृत्यर्थौ इति पूर्वाचार्यवचनं वर्तते। अमुना प्रत्ययार्थस्य प्राधान्यं प्रकृत्यर्थस्य उपसर्जनत्वं च बोध्यते। तेन पचति गच्छति इत्यादौ प्रकृत्यर्थापेक्षया प्रत्ययार्थस्यैव प्राधान्यं स्पष्टीभविष्यति। इदं च पूर्वाचार्यवचनं भावप्रधानमाख्यातमिति ऋषिवचनमूलकमेव। आख्यातशब्दः तिङादिप्रत्ययपरः।
भावो नाम भावना व्यापारः एवञ्च भावप्रधानौ आख्यातौ प्रधानोपसर्जने प्रचय प्रकृत्यर्थौ इत्यादि प्रमाणमनुसृत्य व्यापारः आख्यातार्थ एव आख्यातार्थस्यैव प्रामाण्यो इति स्पष्टमवगम्यते। तस्मात् व्यापारः धार्तर्थः प्रकृत्यर्थभूतस्य धार्तर्थस्य व्यापारस्य प्राधान्यमिति वैयाकरणमतस्य स्मृतिविरोधः प्रसज्यते। अतएव धातुर्धव्यापाराश्रितं कर्तृत्वम् इत्यपि यतो हि तथा वक्तुर्नैव शक्यते, किन्तु आख्यातार्थव्यापाराश्रितं कर्तृत्वम् इत्येव न्याय्यम्। व्यापारस्य धातुर्धत्वाभावात् आख्यातार्थत्वेन पूर्वाचार्यवचनमनुसृत्य तथैव वक्तव्यमिति उक्तत्वात् आख्यातार्थव्यापाराश्रितं कर्तृत्वम् इति कर्तृत्वलक्षणं वक्तव्यम्। एवं धातुर्धफलव्यधिकरणव्यापारवाच्यत्वं सकर्मकत्वम् इत्यपि अयुक्तमेव, किन्तु स्वयुक्त आख्यातार्थव्यापारव्यधिकरणफलवाचकत्वं सकर्मकत्वम् इति वक्तव्यमिति मीमांसकानाम् आशयः। वस्तुतः वैयाकरणमते स्मृतिविरोधः वा अथवा पूर्वाचार्यवचनविरोधः वा यत्किञ्चित् नास्ति। यतो हि व्यापारस्य प्रत्ययार्थत्वे फलमात्रं धात्वर्थतया ग्रामः संयोगवान् इतिवत् ग्रामः गमनवान् इति अनिष्टप्रयोगापत्तिः ग्रामस्य संयोगरूपफलाश्रयत्वात्। यदि शाब्दिकमतरीत्या व्यापारस्यापि धातुवाच्यतां स्वीकृत्य ग्रामस्य संयोगाश्रयत्वेपि व्यापाराश्रयत्वाभावात् ग्रामो गमनवान् इत्यापत्तिः नास्ति इति वक्तुं शक्यते। किञ्च अत्र आख्यातस्य अभावात् आख्यातार्थव्यापाराश्रयत्वे वक्तुं च न शक्यते। यतो हि कृदन्तस्थलेषु आख्यातस्यैव अभावात् पाकः इत्यादौ तत्र आख्यातस्यैव अभावे आख्यातार्थव्यापाराश्रयत्वं कर्तृत्वम् इति कथं वा वक्तुं शक्यते मीमांसकमते। एवञ्च व्यापारस्य धात्वर्थत्वाभावेन व्यापार असत्वे फल अनुत्पत्तिदशायां पाको भवति इत्यनापत्तिः। व्यापार व्यगमे नाम व्यापार निवृत्तौ फलसत्वेपि पाको विद्यते इत्यापत्तिः फलस्य विद्यमानत्वात्। फलानुकूल व्यापार नाशेपि फलस्य वर्तमानत्वात्। किञ्च फलमात्रं न धात्वर्थः किन्तु व्यापारोऽपि। आख्यातार्थस्तु धात्वर्थव्यापारानुकूलो व्यापारः कृतिर्वा इत्यपि वक्तुं नैव शक्यते। व्यापारे धातोः शक्त्यप्युपगमे देहनिष्ठभूत्कारादिरूपव्यापारस्य आत्मनिष्ठ यत्नरूपव्यापारस्य च सर्वस्यापि विकृत्यनुकूलतया व्यापारत्व अविशेषात् धात्वर्थव्यापारेणैव सकलव्यापाररूपवाच्यत्व संभवाच्च पृथक्यत्वे आख्यातस्य शक्तिकल्पनायां गौरवं दुर्वारमेव। किञ्च भावप्रधानमाख्यातमिति विशेषस्मृत्यनुरोधेन प्रधानोपसर्जने प्रचीय प्रकृत्यर्थौ इति सामान्यस्मृतेः सुबर्धविषयिकत्वमेव। तत्र यास्कमहर्षिणः वचनं सार्वत्रिकं भावप्रधानमाख्यातमिति। प्रचीय प्रकृत्यर्थौ इति पूर्वाचार्यवचनं न
न सार्वत्रिकं न व्यापकञ्च। अतः सामान्यविशेषभावस्य अत्र सत्वात् स्मृतिमनुसृत्य प्रकृतिप्रत्ययो प्रत्ययार्थो इति न्यायः केवल सुवर्धविषयक एव। वस्तुतः आख्यायिते सर्वप्रधानीभूतः अर्थः अनेन इति व्युत्पत्त्या धातोरेव आख्यातशब्देन अभिधीयते, न तु प्रत्ययः। आख्यातार्थस्य प्राधान्यं नाम धातोर्थस्य प्राधान्यम् इत्यर्थ एव आयाति, न तु प्रत्ययार्थस्य प्राधान्यमिति। तस्मात् धातुर्थव्यापारस्य प्राधान्ये न यास्कस्मृतिविरोधः वैयाकरणानां मते सम्भवति। एवमेव तदागमे हि तदृश्यते इति न्यायविरोधोऽपि शाब्दिकमते नास्ति। पूर्वमीमांसाशास्त्रे चतुर्थाध्याये द्वितीयपादे पशुना यजेता इत्यादौ तृतीया प्रत्ययार्थस्य एकत्वस्य अविवक्षा यागांगत्वाभावात् इति पूर्वपक्षः कृतः। अनन्तरं शब्दवत्तु उपलभ्यते तदागमे हि तदृश्यते इति समाधानं वक्तुं तस्य भगवता जीवनिना। तदागमे हि तस्य एकवचनस्य आगमे ज्ञानौ यागांगत्वज्ञानौ यथा अन्येषां पशुत्वलौ इत्यादीनामपि इति भगवतः जैमिनेः सूत्रस्य अर्थः। एकवचन सत्वे एकत्वावगतिः, एकवचनाभावे एकत्व अनवगतिः, नाम तदभावे तदभावः इति अन्नव्यतिरेकमूलिका तदागमे हि तदृश्यते इति न्यायः। एतन्न्यायविरोधोऽपि वैयाकरणमते न प्रसज्यते। यतो हि तन्न्यायेन तत्तच्छब्दस्य अन्वयव्यतिरेकाभ्यां तत्तदर्थबोधकताया एव लाभात् प्रत्यार्थस्य प्राधान्यम् इत्यंशस्य लेशतोपि जैमिनेः सूत्रतः अलाभाच्च। अपि च रामेण ब्रह्मणः पचति क्रियते गच्छति स्वपिति इत्यादि सुप्तिगन्तेषु प्रत्ययश्रवणे कारणत्व अपादानत्व कर्तृत्व कर्मत्वादीनाम् अवगतिः न तावता तेषां वाच्यत्वं शास्त्रतः सिद्ध्यति, किन्तु सर्वात्मना प्रत्ययानां द्योतकत्वमेव। नाम प्रकृत्यर्थबोधस्य प्रातिपदिकार्थस्य अथवा धात्वर्थस्य वा एते प्रत्ययाः द्योतका एव, न तु वाचकाः। तस्मात् भावना आख्यातवाच्येव नाम प्रत्ययवाच्य तस्यैव प्रत्ययार्थस्य प्राधान्यम् इति विचारणस्य अवकाशः एव नास्ति। द्योत्यानां वाच्यत्वावाच्यत्वविचारस्य आवश्यकत्वमेव नास्ति, अवकाशः एव नास्ति। तस्माद् वैयाकरणमते तदागमे हि तदृश्यते इति भगवतः जीवनेः सूत्रविरोधः नास्त्येव। अपि च पचति पाकं करोति इति विवरणं लोके प्रसिद्धं सर्वदर्शनसम्मतञ्च। अत्र विवरणवाक्ये सामान्यविशेषभावेन धात्वर्थ एव पाकम् इत्यनेन करोतिना च विव्रियते। अयमेव च महाभाष्यकारस्य सहस्रवणे सिद्धान्तः। तत्र हि क्रियावचनो धातुरिति न्यासे कथं पुनर्ज्ञायते क्रियावचनाः पचादयः इति शङ्कायां
यदेतेषां करोति न सामानाधिकरण्यं किं करोति पचति किं करिष्यति पश्यति किमकार्षीतु अपाक्षीतु इत्येवं रीत्या समाधानम् उक्तम्। पचादीनां क्रियावाचित्वे करोति न सामानाधिकरण्यस्य हेतुत्वेन उपादानात्तु करोति न विवरणमपि धातोरेवाति सुस्पष्टम्। एवञ्च यन्निष्ठतया प्रश्नविषयकक्रियायाः प्रतीतिः तन्निष्ठतयैव उत्तरभूत पचति शब्दवाच्यक्रियायाः प्रतीतिः। एषा रीतिः लोकप्रसिद्धैव। पचति करोत्योः सामान्यविशेषभावेन समानाधिकरण्यं तत्र क्रिया प्रश्नजनकजिज्ञासायाः तद्विषयोत्तरेणैव निरासात् पचादीनां क्रियावाचित्वं तन्निबन्धनं च धातुत्वं सिद्ध्यति। तस्मात् प्रकृतिभूतक्रिया विवरणात् पचति इत्यत्रापि भावनायाः प्रकृत्यर्थस्यैव न्याय्यत्वम्। प्रत्ययार्थप्रधानमिति न्यायस्य प्रवृत्तिरस्ति वा न वा? कुत्र प्रवृत्तिः कुत्र अप्रवृत्तिः इत्यपि शङ्का जायते खलु। तत्र फलव्यापारयोः व्यापारस्यैव प्राधान्यमिति सिद्धान्तः, न तत्र विप्रतिपत्तिः। परन्तु व्यापारस्य प्राधान्यं प्रतीवाच्यत्वाधीनं, प्रतीवाच्यस्य व्यापारस्य प्राधान्यं प्रत्ययार्थप्रधानमिति न्यायमूलकम् इत्येवं मीमांसकानाम् आशयः। परन्तु प्रत्ययार्थप्रधानमिति न्यायः न सार्वत्रिकः, दोषग्रस्तत्वात्। न्यायस्वरूपं तु प्रकृतिप्रत्ययो प्रत्ययार्थं सहभूतः तयोः प्रत्ययार्थप्रधानमिति पूर्वाचार्यैरुक्तम्। तस्य इमर्थः प्रकृतिप्रत्ययौ अर्थं सहभूतः एकोपस्थितिविषयीकुरुतः न भेदेन। तत्र च प्रकृत्यर्थापेक्षया प्रत्ययार्थस्य प्रत्ययबोध्यविशेष्यस्य प्राधान्यम् इति न्यायस्य अर्थः। तेन विशेष्यतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययजन्य उपस्थितिः हेतुरिति कार्यकारणभावः सिद्ध्यति। तथा च पक्ववान् पाकं कृतवान् इति विवरणदर्शनात् तत्र प्रकृत्यर्थप्रत्ययार्थयोः अनन्यापत्तिः। पच धातोः क्तवतु प्रत्यये पचो वः इति सूत्रेण निष्ठातकारस्य वकारे पक्ववान् इति रूपं सिद्ध्यति। स च प्रत्ययः कर्तरिकुतु इति सूत्रेण कर्तृध्ये भवति। विक्लित्यनुकूल बोधकारक व्यापाराश्रयः इति बोधः जायते, परन्तु तत्र तयोरन्वयः नोपपद्यते। यतो हि पाकः कर्मकारकं, तावत् प्रत्ययार्थः कर्तृकारकं, कर्तरिकुतु इति सूत्रे अधिकारे विधानात्। किञ्च अरुणाधिकरणोक्तसिद्धान्तरीत्या च पक्ववान् इत्यत्र प्रकृत्यर्थप्रत्ययार्थयोः अनन्यापत्तिश्च। यतो हि अरुणयापिङ्गाक्षायेकः इन्या सोमं क्रीणाति इति अरुणवाक्ये अरुणया इत्यादि तृतीयान्तार्थानां परस्परं नान्वयः, क्रियापेक्षाणां तेषां परस्परान्वय औपयिक आकाङ्क्षाविरहात्। किन्तु सर्वेषां क्रियायामेव अन्वयः वक्तव्यः।
तेषां परस्परं परिच्छेद्य परिच्छेदकभावेन अन्वयस्तु पाश्चात्य बोधविषयक एव किंच कारकान्वय यथावच्छेदकत्वं कारकत्वमिति सिद्धान्तरीत्या च प्रकृत्यर्थप्रत्ययार्थयोरुभयोरपि नाम प्रकृत्यर्थस्य कर्मकारकस्य प्रत्ययार्थस्य कर्तृकारकस्य परस्पर अन्वय असंभवश्च तस्मात् प्रत्ययार्थप्रधानमिति न्यायस्य अप्रवृत्तिरेव व्यापारस्य धातुर्धत्ते न किञ्चित् विप्रतिपत्तिः। एतावता अस्मिन् पाठे सारभूततया कर्मवद्भावस्य कुत्र प्रवृत्तिः कुत्र अप्रवृत्तिः अप्रवृत्तौ को हेतुः इत्येवं विचारः तथा मीमांसकमतरीत्या प्रत्ययार्थप्रधानमिति न्यायस्य स्वरूपम् एवमेव तदागमे हेतुर्दृश्यते इति न्यायस्य स्वरूपम् व्यापारस्य न आख्यातार्थत्वं किन्तु सर्वथा धात्वर्थत्वमेव प्रकृतिप्रत्यार्थयो प्रत्यार्थस्य प्रधानमिति न्यायः न सार्वत्रिकी केवल सुबन्ध विषयिका अतः तिगन्तेषु तन्न्यायस्य प्रवृत्तिरेव नास्ति इत्येते विषयाः अत्र विचारिताः।